अद्य 70तमः श्लोकः विचारणीयः वर्तते। श्लोकः अस्ति तस्मिन् समावेशितचित्तवृत्तिं इन्दुप्रभामिन्दुमतीमवेश्य प्रचक्रमेव पुनरुग्रहया सविस्तरं वाक्यमिदं सुनन्दा। प्रचक्रमे क्रमोपाद विक्षेपे धातुः अस्ति। तस्य द्वितीय रूपं वर्तते प्रउत्सर्गः। प्रचक्रमे अस्य अर्थः भवति प्रारेभे, प्रारब्धवती किल, प्रारंभ किया। प्रचक्रमे प्रारब्धवती किल, प्रारंभ किया। का प्रचक्रमे तो सुनंदा। सुनंदा या वर्तते सा वक्तुं प्रचक्रमे। सुनंदा कीदृशी अस्ति तो अनुक्रमज्ञा, क्रमं या जानाति, कथं वक्तव्यम् इति वचनस्य क्रमं या जानाति कि पूर्वं किं वक्तव्यं पश्चात् किं वक्तव्यं। तत्र पूर्वोक्तानां वाक्यानां इदानीम् उच्यमानानां च वाक्यानां यथा सम्बन्धः भवेत्, असम्बद्धं वाक्यं न भवेत्, एवं वचनस्य यः क्रमः वर्तते तं क्रमं या जानाति तो अनुक्रमज्ञा सुनंदा वक्तुं प्रचक्रमे। कथं वक्तुं प्रचक्रमे, किं वक्तुं प्रचक्रमे तर्हि अत्र पदं दत्तं वर्तते वाक्यं। तो वाक्यं वक्तुं प्रचक्रमे, न तु केवलं पदम् अपितु वाक्यं। वाक्यं भवति पदसमूहः। योग्यता कांक्षा सत्ति युक्तानां पदानां यः समुच्चयः समूहः भवति स एव वाक्यं कथ्यते। तत् किं वक्तुं प्रचक्रमे तो वाक्यं वक्तुं प्रचक्रमे। कीदृशं वाक्यं तो सविस्तरं, विस्तरेण सह यत् वर्तते वाक्यं तत् सविस्तरं वाक्यं। पूर्वमपि उक्तं यत् शब्दस्य विस्तरः भवति, किन्तु अन्यस्य द्रव्यस्य काष्ठादेः विस्तारः भवति। विस्तार शब्द का हम प्रयोग करेंगे किसी द्रव्य पदार्थ का विस्तार बताना हो कि एक लकड़ी का विस्तार है, टेबल का विस्तार है, किंतु शब्द का विस्तार कहना हो तो विस्तर शब्द का प्रयोग होगा। प्रथमे वाव शब्दे इति पाणिनि सूत्रं वर्तते। तो सविस्तरम इदम वाक्यं वक्तुं प्रचक्रमे। किं कृत्वा तो अवेक्ष्य दृष्ट्वा, सा सुनंदा दृष्टवती। अवेक्ष्य दृष्ट्वा, किं दृष्ट्वा तो इंदुमतीम अवेक्ष्य, इंदुमतीम अवेक्ष्य दृष्ट्वा। कीदृशीम् इंदुमतीम तो इंदु प्रभाम। इंदु चंद्रः भवति, चंद्रस्य प्रभा अस्ति कान्तिः। तो इंद्रोः चंद्रस्य प्रभा इव प्रभा
यस्याः वर्तते ताम इंदुप्रभाम इंदुमतिम अवीक्ष्य पुनः कीदृशीं तस्मिन् समावेशित चित्तवृत्तिं तस्मिन् अजे समावेशिताः सन्ति समग्राः चित्तवृत्तयः चित्तव्यापाराः यस्याः ताम् इंदुमती अजसमीपं यदा गतवती तो इंदुमत्याः मनः अजे एव लग्नम् मनसः ये व्यापाराः भवन्ति चित्तवृत्तयः भवन्ति तो सर्वाः चित्तवृत्तयः तस्मिन्नेव अजे संलग्नाः तो तस्मिन् अजे समावेशिताः चित्तस्य वृत्तयः चित्तव्यापाराः यया ताम् इंदुप्रभां चंद्रप्रभां चंद्रवत् शोभमानां भासमानां इंदुमतिम् अवेक्ष्य दृष्ट्वा तत्र अनुक्रमज्ञा सुनंदा सविस्तरम् इदं वाक्यं वक्तुं प्रचक्रमे। ईश वर्तते अर्थः भावः कः अस्ति यदा इंदुमती अजसमीपं गतवती तदा इंदुमत्याः मनः अजे एव संलग्नं तो मनः संलग्नं तत्रैव मनः आसक्तं वर्तते तसा चित्रिता इव भवति चित्रवत् स्थिता भवति पुनः चंद्रवत् सा प्रकाशमाना वर्तते सुनंदा दृष्टवती यम अग्रे न गच्छति अस्य मनः अत्रैव संलग्नं यतोहि इंद्रियाणि कार्याणि कुर्वन्ति मनः संयोगेन तो मनस्तु अत्र संलग्नं वर्तते तर्हि चरणः अपि कार्यं न करोति हस्तौ अपि कार्यं न कुरुतः तो एतादृशीं स्थितिं यदा अवगतवती सुनंदा तदा सा विचारितवती एतत् वक्तव्यं विस्तरेण एतत् वक्तव्यं तो अग्रे किम् उक्तं सुनंदया तस्य भूमिका यत्र पिता कृता तत् सविस्तरं वाक्यमिदं सुनंदा वक्तुं प्रचक्रमे या अनुक्रमं जानाति वचनस्य अवसरं जानाति तस्मिन् प्रसंगे किं वक्तव्यम् एतत् सा जानाति यतोहि शब्दः यः वर्तते सौभाग्यात् सर्वाणि इन्द्रियाणि अस्माकं सन्ति यस्य वागीन्द्रियं न भवति स वक्तुं न प्रभवति अतः भगवता महती कृपा कृता वागीन्द्रियं प्रत्तं तो वागीन्द्रियस्य दुरुपयोगः न भवेत् एतादृशः शब्दस्य उच्चारणं न भवेत् येन हिंसा भवेत् अतः यथावसरं शब्दस्य प्रयोगः कर्तव्यः अतएव श्रुतिः अस्ति न एकः शब्दः सम्यक् ज्ञातः पुनः सुप्रयुक्तः तत्प्रयोगे शोभनत्वं किं वर्तते तो यथावसर प्रयोगः तत्र कर्तव्यः तो अनुक्रमज्ञा इत्यनेन महाकविः सूचयति यत् सुनंदा शब्द प्रयोगं जानाति कस्मिन् प्रसंगे कस्य शब्दस्य प्रयोगः कर्तव्यः इति पुनश्च इंदुप्रभां वर्तते तर्हि यत्र अलङ्कारः कः भविष्यति अलङ्कारः वर्तते उपमा वर्तते तत्रापि उपमा वर्तते लुप्तोपमा कस्य कस्य लोपः वर्तते इंदुप्रभाम् अत्र इंदुः इति तु उपमानम् इंदुः अस्ति अत्र उपमानम् इंदुः नास्ति इंदुप्रभा वर्तते
तो प्रभा इंदु प्रभा उपमानं वर्तते, इंदुमत्याः या प्रभा वर्तते सा भवति उपमेया। तो उपमानस्य अत्र लोपः वर्तते। इंदु प्रभा यथा उच्यते न कि मृगनयना, तो अत्र मृगेन नयनस्य उपमा न दीयते, मृगेन न दीयते अपि तु मृगस्य नयनेन या मृगस्य नयनाभ्याम् उपमा दीयते। तर्हि मृग नयन नयना इति वर्तते कि मृगस्य नयने इव नयने यस्याः सा मृग नयना। तत्र पूर्व नयन शब्दः यः वर्तते स वर्तते उपमानवाचकः, तस्य लोपः भवति। सप्तमी उपमान पूर्वपदस्य बहुव्रीहिः उत्तरपद लोपश्च इति वार्तिकेन लोपः भवति। तथैव अत्र इंदुप्रभा इत्यत्र पूर्वप्रभा शब्दः यः वर्तते स वर्तते उपमानवाचकः, तस्य लोपः जातः। तर्हि उपमानं यत्र लुप्तं वर्तते एवञ्च इवादि शब्दः अपि नास्ति, तो द्विलुप्ता अत्र उपमा वर्तते। तस्मिन् समावेशित चित्तवृत्तिम् इंदु प्रभामिन्दुमतीमवेक्ष्य रचतमेव तुमसूत्रमज्ञा सवेस्तरं वाक्यमिदं सुनन्दा। इक्ष्वाकुवंशं विवाणा कपोषयित्या हितलक्षणो भूत् काकुत्स्थशब्दं अभूत कः अभूत। तर्हि ककुत्स्थः इति ककुत्स्थ नामकः ककुत्स्थ विषये पूर्वमपि आख्यायिकाया आसीत्। सा उक्ता यत् इन्द्रः तत्र वृषभः भवति और तस्य ककुदी स्थित्वा स शिववत् युद्धं कृतवान्। ककुदी स्थितः सः तस्मात् कारणात् ककुत्स इति वर्तते। तो अजस्य वंशस्य वर्णनम् अत्र विधीयते। ककुत्सः इति नामकः अभूत्। कः अभूत्? तो इक्ष्वाकु वंश्यः। इक्ष्वाकूनां वंशे यः जातः इक्ष्वाकु वंशे भवः, तो इक्ष्वाकु वंश्यः स आसीत्। अस्य वंशः वर्तते इक्ष्वाकु वंशः। पुनः अयम् अस्ति नृपाणां ककुदं। ककुद शब्दस्य अत्र अर्थः वर्तते श्रेष्ठः। नृपाणाम् अयम् अस्ति श्रेष्ठः वर्तते। तत्र मल्लिनाथेन लिखितं यत् तेन मल्लिनाथेन तु सर्वे कुश ग्रन्थाः उल्लिख्यन्ते। ककुच्च ककुदं श्रेष्ठे वृषांसे राजलक्ष्मणी एते अर्थाः सन्ति। तत्र ककुदं श्रेष्ठे वर्तते। तो नृपाणां स ककुदम् आसीत्। तो ककुद शब्दः नपुंसकलिङ्गः भवति यदा सा श्रेष्ठपर्यायः भवति। अतएव ककुदम् इति उक्तं, न तु ककुदः इति उक्तम्। एवमेव प्रधान शब्दस्य विषयेपि वर्तते कि प्रधान शब्दः अपि श्रेष्ठवाचकत्वेन यदा प्रयुज्यते सर्वश्रेष्ठवाचकत्वेन, तर्हि तत्र नपुंसकत्वम् एव भवति। अतएव नैषधेऽपि प्रयोगः वर्तते। द्विषां निषेधा निषधः प्रधानम्। नलः निषधः प्रधानम् अस्ति। प्रधानम् आचार्यः एवं वर्तते। तत्र प्रधानः इति पुल्लिङ्गेऽपि प्रयोगः भवति, किन्तु प्रधान शब्दः अजहल्लिङ्गत्वेन नापि प्रयुक्तं वर्तते। तो नृपाणां ककुदं श्रेष्ठः स अस्ति। इक्ष्वाकु वंशजः अयं वर्तते। और ककुत्स्थ इति तस्य नाम वर्तते। और पुनः
कीदृशः अयं वर्तते आहितलक्षणः आहितलक्षणशब्दः योगरूढः अस्ति। अस्य अर्थः भवति गुणैः प्रसिद्धः। यः पुरुषः गुणैः प्रसिद्धः भवति न तु दोषैः। प्रसिद्धिस्तु द्विधा भवति। प्रसिद्धिं सर्वे इच्छन्ति कि ममेव प्रसिद्धिः भवतु, अतएव सर्वे वक्तुम् इच्छन्ति किन्तु श्रोतुं स्वल्पम् इच्छन्ति। यतोहि वचनेन प्रसिद्धिः भवति, यशः भवति। तो प्रसिद्धेः कृते त्वरा तथा न विधेया। प्रसिद्धि यदि गुणाः सन्ति तर्हि गुणैः प्रसिद्धिः स्वयमेव तत्र भवति। एवं न कर्तव्यं यत् सभायां यदि कश्चित् मां न पृच्छति तर्हि घटः तत्र वर्तते, तो घटः यः अस्ति तम् उत्थाय घटः स्फोटनीयः येन सर्वेषां ध्यानाकर्षणं भवेत्। अथवा स्वपटः वर्तते स एव छेदनीयः। अथवा गानं यदि न गानविद्या नास्ति न आयाति तर्हि रासवरोधनं कर्तव्यं, तेनापि प्रसिद्धिः भवति। घटं भित्त्वा पटं छित्त्वा कृत्वा रासवरोधनं, तो येन केनापि प्रसिद्धः पुरुषो भवेत् इति अस्ति। तो सापि घटं भित्त्वा पटं भित्त्वा कृत्वा रासवकर्तनं घटं कार्यं साधयेद्धिमान् न स्वकार्यं तु नास्ति। घटं भित्त्वा पटं छित्त्वा कृत्वा रासवरोधनं और पुनः तृतीय येन केन प्रकारेण प्रसिद्धः पुरुषो भवेत्। येन केन प्रकारेण प्रसिद्धः पुरुषो भवेत्। तो एतादृशी प्रसिद्धिः अप्रसिद्धि एव वरं वर्तते तदपेक्षया। तो आहितलक्षणः इत्यस्य अर्थः वर्तते विश्वकोशे यत् गुणैः प्रतीते तु कृतलक्षण आहितलक्षणौ। कृतलक्षणः आहितलक्षणः इति द्वौ शब्दौ स्तः कस्य कृते? यः गुणैः प्रतीतः भवति, गुणैः यः प्रसिद्धः भवति। तो अयं यः काकुत्स्थ नामकः इक्ष्वाकुवंशजः राजा यः वर्तते स गुणैः प्रसिद्धः अस्ति अभूत्। तो आहितलक्षणः काकुत्स्थः इति नामकः नृपाणां श्रेष्ठः इक्ष्वाकुवंश्यः राजा अभूत्। यतः परम् उत्तरकोशलेन्द्राः दधति धारयन्ति। दुधाय धारण पोषणयो दधाति धत्तः दधति। तो उत्तरकोशलेन्द्राः, उत्तरकोशलानाम् इन्द्राः मने राजानः श्रेष्ठाः। उत्तरकोशलेशाः ये सन्ति, उत्तरकोशलजनपदस्य ये प्रशासकाः राजानः सन्ति, ते किं कुर्वन्ति? काकुत्स्थ शब्दं धारयन्ति। ते सर्वे काकुत्स्थ शब्देन उच्यन्ते। उत्तरकोशलानां यावन्तः राजानः अभूवन् ते ककुत्स्थात् परं ककुत्स्थस्य अपत्यम् इति व्युत्पत्त्या काकुत्स्थ शब्देन ते सर्वे राजानः प्रसिद्धाः अभवन्। तो ककुत्स्थः आसीत्, तस्य नाम आसीत् पुरञ्जयः वस्तुतः, किन्तु ककुदी स्थित्वा युद्धं स कृतवान्। तद्वशात् ककुत्स्थ इति प्रसिद्धः। पुनश्च उत्तरकोशलेन्द्राः श्लाघ्यं प्रशंसनीयं काकुत्स्थ शब्दं यतः यस्मात् धारयन्ति। काकुत्स्थ पदेन ककुत्स्थ वंशजाः एव उच्यन्ते। तो उत्तरकोशलेन्द्राः ये सर्वे राजानः सन्ति, उत्तरकोशलानां ये राजानः सन्ति, ते कीदृशाः भवन्ति? ते सन्ति उन्नतेच्छाः। उन्नता वर्तते इच्छा येषां ते, तेषाम् इच्छा स्वल्पा न भवति, उन्नता भवति। स्वल्पं न चिन्तयन्ति, विश्वस्य हितं चिन्तयन्ति, न तु स्वकीयं हितं चिन्तयन्ति।
धनमपि यदि अर्जयन्ति तर्हि त्यागार्थं धनम् अर्जयन्ति, त्यागाय समृतार्थानाम् इत्यादि पूर्वम् उक्तम् अस्ति। ते उन्नतेच्छाः सन्ति। उन्नतेच्छाः तो उन्नतेच्छाः महेच्छाः महाशयः इति पर्यायवाचित्वेन स्वीकरणीयम्। महाशयः उच्यते महाशय, तो महान् यस्य आशयः वर्तते, अंतःकरणं महान् महत् भवति, अर्थात उन्नताः विचाराः यत्र भवन्ति, उन्नताः इच्छाः भवन्ति, एवं महाशयः महेच्छः एवं च उन्नतेच्छः इति सर्वे शब्दाः समानार्थकाः सन्ति। ते उन्नतेच्छाः ये सन्ति, महाशयाः ये सन्ति, उत्तर कौशलेन्द्राः, ते यतः काकुत्स्थात् आरभ्य काकुत्स्थ इति शब्दं ते दधति धारयन्ति, सर्वे काकुत्स्थ पदेन संबोध्यन्ते। रामः अपि काकुत्स्थः, दशरथः अपि काकुत्स्थः, अजः अपि काकुत्स्थः वर्तते। इक्ष्वाकुवंशः ककुतं नृपाणां काकुत्स्थैर्याहितलक्षणो काकुत्स्थशब्दं यत उन्नतेच्छा साध्यं ददत्योत्तरकौशलेन्द्रः महेन्द्रमास्थाय मोक्षरूपं यः संयति प्राप्तविनाकीया चकार बाणैरसुराङ्गनां गण्डस्थले प्रोषितभद्रलेखाः। तो यह ककुत्स्थः किं कृतवान्? चकार। यह ककुत्स्थः चकार। स ककुत्स्थः कीदृशः आसीत् तर्हि दीयते प्राप्त पिनाकी लीला। प्राप्ता पिनाकिनः शिवस्य लीला विलासः चेष्टा येन सः यः शिववत् चेष्टां करोति। कुत्र? तर्हि संयति। अत्र संयत शब्दः तकारान्तः अस्ति। तो सप्तम्यां वर्तते युद्धे संयत शब्दः अत्र युद्धवाचकः वर्तते। तर्हि संयति प्राप्ता पिनाकिनः शिवस्य लीला येन सः। कथं? तो शिवः यः वर्तते स वृषभे आरुह्य युद्धं करोति, वृषभारूढः वर्तते। तो अयमपि किं कृतवान् कि महोक्ष रूपं महेन्द्रम् आस्थाय। महान् यः वर्तते उक्षा, गवेन्द्रः वृषभः, उक्षण शब्दः वर्तते, तस्य अर्थः भवति वृषभः। तो महान् यः उक्षा वर्तते स महोक्षः। महोक्ष शब्दः अयम अचतुर विचतुर सुचतुर इत्यादि दीर्घेन सूत्रेण निपातितः वर्तते, अच प्रत्ययान्तः वर्तते। तर्हि महान्तं वृषभं महेन्द्रं, महान्तं महावृषभरूपम् इन्द्रम् आस्थाय तत्र अधिरुह्य संयति प्राप्त पिनाकी लीला यः ककुत्स्थः चकार कृतवान् किल। किं कृतवान्? तो गण्डस्थलिः कपोलस्थलिः। कासां कपोलस्थलिः? तर्हि असुराङ्गणानाम्। असुरान् ये भवन्ति सुरविरोधिनः, तेषां याः अङ्गनाः सन्ति, अङ्गनाः सुन्दर्याः। अङ्गना शब्देन सर्वा स्त्रियः वक्तुं न शक्यन्ते। प्रशस्तानि अङ्गानि यासां भवन्ति। तो अङ्गनानां गण्डस्थलिः कपोलस्थलिः अर्थात् कपोलान्, स्थल्याकार विस्तृतान् कपोलान्। कपोलः यः वर्तते सः स्थल्याकारः विस्तृतः कपोलः। एवं न भवति कपोल तत्र अंतर्गतः धसा हुआ कपोल नहीं, उठा हुआ विशाल विशाल असुरांगनाओं के बड़े बड़े जो कपोल स्थली के आकार के थे। तो गंडस्थली
किम चकार प्रोसित पत्र लेखा। पत्र लेखा माने पत्र रचना। असुरांगनाः स्वकपोलं मंडयितुं तत्र पत्राणां लेखनं कारयन्ति स्म। पत्राकार रचना भवति कुंकुमादिना कि पत्राकार रचना। तो पत्रलेखा प्रोसिताः याभ्यः ताः चकार। असुर की स्त्रियों के कपोल स्थल से पत्र लेखाओं का प्रवास कर दिया इन्होंने। अर्थात इनके द्वारा सभी असुर मारे गए, असुरांगनाएं विधवा हो गई। तो अपने को अलंकृत करने के लिए किसके लिए अलंकृत करेंगी? तो पत्र लेखाओं का निर्माण उन्होंने अपने कपोलों में छोड़ दिया, बंद कर दिया। तो यह बाणैः स्वशरैः असुरांगनानां गंडस्थली प्रोसित पत्र लेखा चकार। गंडस्थली इति उद्देश्यं वर्तते और प्रोसित पत्र लेखत्वं तत्र भवति विधेयं भवति। माने पत्र रचना पत्र लेख रहिताः गंडस्थली चकार। महेन्द्रमास्थाय महोक्षरूपं यः संयति प्रातिनिधिनाकिलीलः चकार बाणैः सुरांगनानां गण्डस्थलीरोषितपत्रलेखा। ऐरावतास्फालनविश्लथं यः संघट्टयन्नं गदनं गदेन उपेयुषा स्वाविमूर्तिमग्र्या अर्थाक्षणं गोत्रविदोदितस्थौ। यह कहा तो ककुत्स्थस्य वर्णनं वर्तते, अजस्य पूर्वजस्य वर्णनं वर्तते। तो यह अधितस्थौ इति तत्र अस्ति पुस्तके, किंतु तद्रूपं न भवति, तस्थौ भवति। तस्थौ तो अधितस्थौ। तो अधितस्थौ अत्र द्रष्टव्यं किमपि। नहीं, सम्यक् अस्ति। अधितस्थौ इति सम्यक् वर्तते। मयूरीनाथ लिखति अधितस्थौ अधिष्ठितवान् तत्र स्थादिस्वभ्यासेन चाभ्यासस्य। स्थादिषु अभ्यासेन चाभ्यासस्य इति अभ्यासेन व्यवायेपि सत्वं जातं। स्था धातु अस्ति न, तत्र त इति अभ्यासः वर्तते। पुनः अधि इत्यत्र ईण वर्तते, माने ईणन्तः उपसर्गः अस्ति। तो त इति अभ्यासस्य व्यवधाने सत्यपि तत्र सकारः जातः। स्था धातुः स वर्तते दन्त्य सकारः, तस्य स्थाने मूर्धन्य सकारः जातः। तदनन्तरं श्नुत्वं जातं। तो अधितस्थौ इत्येव रूपं साधु अस्ति। अधितस्थौ तो अधिष्ठितवान् स ककुत्स्थः उपविष्टवान्। कुत्र अधितस्थौ तर्हि उच्यते अर्धासनं। कस्य अर्धासनं? तो गोत्रभिदः। गोत्रभिदः गोत्राः सन्ति पर्वताः। गो शब्देन पृथिवी अस्ति गृह्यते। तद्गां पृथिवीं ये त्रायन्ते ते गोत्राः। और गोत्रान् यः भिन्नति या भिन्नवान् पर्वतानां पक्षच्छेदं यः कृतवान् स अस्ति गोत्रभिद्। पूर्वं पर्वताः पक्षिणः आसन्, ते यत्र उपविशन्ति नाशः भवति। अतः इन्द्रेण स्ववज्रेण पर्वतानां पक्षच्छेदः तत्र कृतः। अतएव गोत्रभिद् स उच्यते। तो गोत्रभिदः अर्धासनं
ककुत्स्थ नामकः यः राजा स इन्द्रस्य अर्धासने उपविशति। इन्द्रस्य आसनं वर्तते, तस्मिन्नेव अर्धासने उपविशति, अर्थात् ककुत्स्थस्य इन्द्रस्य अर्धासने अधिकारः आसीत्। अर्धासनम् इत्यत्र विग्रहः कथं भवेत्? तो आसनस्य अर्धम्, अर्धं नपुंसकम् इति सूत्रं वर्तते। नपुंसकलिङ्गः यदा अर्धशब्दः भवति और सोर्ध शब्दः यदि समान सवाचकः, हाफ हाफ का बोधक होता है, आधा, एक रोटी का आधा, तो अर्धम भवति। अर्धः इति यदि उच्यते तदा तु अंशः अपि भवितुम् अर्हति, कस्यचित् खण्डः अपि भवितुम् अर्हति। तो अर्धं नपुंसकम् इत्यनेन समासः, अतएव आसनस्य अर्धभागे स तिष्ठति स्म ककुत्स्थः। कस्य त गोत्रभिदः, कस् कीदृशस्य गोत्रभिदः? तो उपेयुषः माने प्राप्नुवतः, प्राप्तवतः। किं प्राप्तवतः? तर्हि स्वामपि अग्र्यां मूर्तिं प्राप्तवतः। गोत्रभिदः अर्धासनम् अधितष्ठौ। पुनः कीदृशम् अर्धासनं वर्तते? तर्हि अस्ति ऐरावतास्फालन विश्लथम्। ऐरावतः यः वर्तते गजः, तस्य यत् वर्तते आस्फालनम्। तो ऐरावतस्य यदस्ति आस्फालनम्, ताडनम्, तेन विश्लथम् आसनं भवति। इन्द्रः अस्ति, ऐरावतः गजः वर्तते, ऐरावत गजस्य उपरि वर्तते आसनं वर्तते। तर्हि इन्द्रः यः वर्तते स गमनाय ऐरावतं प्रेरयति। तो ऐरावतं यदा प्रेरयति ताडनेन, तदा आसनम् अपि किमपि शिथिलं भवति। तो ऐरावतस्य आस्फालनेन विश्लथम् अग्र्यं गोत्रभिदः अर्धासनं जः अधितष्ठौ। कथम अधितष्ठौ? तो संघट्टयन्, राजा की दिशा वर्तते, तो संघट्टयन् संघर्षयन्। किम संघट्टयन्? तो अंगदम् अंगदेन। अंगदः वर्तते बाहुभूषणम्, तो इतः इन्द्रः उपविष्टः वर्तते, अयम् इतः उपविष्टः वर्तते, तो स्थानं यदस्ति तत् संकीर्णं वर्तते। तो अस्य अंगदेन तस्य अंगदः यः भवति स संघट्टितः भवति। तो स्वांगदे नहीं, भवान् इतः आगच्छति और अर्धं यावत् ममाधिकारः वर्तते आसने, अपसरतु भवान्। पुनः सोऽपि वदति नहीं, अत्रैव अहम् अस्मि, भवान् इतः आगच्छति। एवं अंगदेन अंगदं संघट्टयन् यः ककुत्स्थः ऐरावतास्फालन विश्लथम् स्वामपि अग्र्यां मूर्तिम् उपेयुषः गोत्रभिदः अर्धासनम् अधितस्थौ। अर्थात इंद्रस्य राज्ये अस्य अधिकारः वर्तते, स्वर्गस्य अधिकारः अस्ति। स्वर्गे यथा अधिकारः वर्तते इंद्रस्य, तथैव अधिकारः वर्तते ककुत्स्थस्य। तो ऐरावतास्फालन विश्लथं यः संघट्टयन्नङ्गदमङ्गदेन उपेयुषः स्वामपि मूर्तिमद्याम् अर्धासनं गोत्रभिदो षष्ठौ। जातः कुले तस्य गिरोर्कीर्तिः प्रतिष्ठते
कुले ककुत्स्थस्य कुले जातः कः नृपतिः दिलीपः राजा दिलीपः तस्यैव कुले जातः कीदृशः स दिलीपः तो कुलप्रदीपः कुलं वंशं च दीपयति कस्मिंश्चिदपि कुले बहूनि अपत्यानि भवन्ति तत् किञ्चित् अपत्यं सा पुत्री भवतु अथवा पुत्रः भवतु तत् कुलं प्रकाशयति तत् कुलं प्रसिद्धिं प्रति नयति तो कुलं यः प्रकाशयति स एव उच्यते कुलप्रदीपः तो दिलीपः यः आसीत् स कुलप्रदीपः आसीत् पुनः कीदृशः स आसीत् तो उरुकीर्तिः उरुः बहुः कीर्तिः यस्य सः अथवा उरवः कीर्तयः यस्य सः अथवा उरुभ्यः कीर्तयः यस्य सः उरु शब्दः विशेषणं वर्तते उकारान्तं वर्तते तर्हि ओतो गुणवचनात् इति सूत्रेण गुणवाचकः यः शब्दः भवति उकारान्तः ततः स्त्रियां ङीप् प्रत्ययः विकल्पेन भवति अतएव बहवः बालिकाः गच्छन्ति इत्यपि सम्यक् बह्व्यः बालिकाः गच्छन्ति इत्यपि सम्यक् तथैव अत्र उरवः बहवः कीर्तयः यस्य स उरुकीर्तिः अथवा उर्व्यः कीर्तयः यस्य स उरुकीर्तिः अर्थात् विशालकीर्तिः महाकीर्तिः महायशस्वी राजा तत्र बभूव तस्य कुले जातः तस्य इत्यस्य तस्य ककुत्स्थस्य कुले स जातः और यह कीदृशः आसीत् तो यह एकोनशतम् अश्वमेधान् चकार यह कश्चित् राजा शतम् अश्वमेध यज्ञान् करोति स साक्षात् इंद्रपदस्य अधिकारी भवति तो यदा अयम् ऊनशतम् अश्वमेधान् यज्ञान् चकार तदा यः स्वर्गस्य राजा वर्तते यः इन्द्रः तस्मिन् ईर्ष्या जाता रे अयं तु मदीयं पदं पदं ग्रहीतुम् इच्छति जिघृक्षति अयम् असूया जाता तो दिलीपेन एतद् यदा जातं तदा तेन निश्चयः कृतः नहीं मम एकोनशतम् एव अश्वमेधा भवन्तु किन्तु इन्द्रस्य कष्टं न भवतु इन्द्रः असूया युक्तः न भवतु स मह्यं न असूयतु कथयति स यः दिलीपः शक्राभ्यसूया विनिवृत्तये शक्रस्य इन्द्रस्य या वर्तते अभ्यसूया ईर्ष्या गुणेपि दोषात् विस्करणम् असूया भवति तो शक्रस्य या अभ्यसूया वर्तते तस्याः अभ्यसूयायाः विनिवृत्तये निराकरणाय यः एकोनशतक्रतुत्वे अतिष्ठत् एकोनशतं क्रतवः यस्य स एकोनशतक्रतुः दिलीपः एकोनशतक्रतोः भावः एकोनशतक्रतुत्वं तस्मिन्नेव तस्थौ अर्थात् दिलीपः एकोनशतमेव क्रतून् यागान् कृतवान् पूर्णं न कृतवान् तत्र शततमं यागं तत्र हेतुः अस्ति इन्द्रस्य अभ्यसूयायाः निवृत्तिः तत्र हेतुः अस्ति तो एतादृशाः अत्र राजानः महेच्छाः भवन्ति महाशया भवन्ति ये स्वर्गमपि नेच्छन्ति स्वर्गस्य अधिकारी यदि भवान् अस्ति स्वपदे भवान् तिष्ठतु तदर्थं किमर्थं षड्यन्त्रस्य आश्रयणं कर्तव्यं
किमर्थम एवं कर्तव्यम? अतः ईदृशः दिलीपः राजा अभवत्। तज्जातः कुले यस्य किलोरुकीर्तिः कुलप्रदीपो नृपतिर्दिलीपः अतिष्ठदेको न शतक्रतुत्वे शतकाव्यसूयान्विनिवृत्तयः यस्मिन् महिंसा शतिवाणीनां निद्रां विहारादपदे गतानां वादोऽपि नासं शतंशुकानि दिलीपस्य प्रशासनं कीदृशम् आसीत्? तत्र कश्चिदपि परदारान् प्रति अभिलाषं न करोति स्म। परदारस्पर्श विषये संकल्पमपि मन्ये न करोति स्म। एतादृक् प्रशासनम् आसीत्। दिलीपस्य भयम् आसीत् कि कश्चिदपि धर्मस्य अतिक्रमणं न कुर्यात्। तो कथयति यत्र वातः यः वर्तते सः अपि अंशुकानि न असंशयत्। दिलीपस्य भयेन नायिकानां वस्त्राणि अपि न शिथिलीचकार। वातः अपि बिभेति यदि स्त्रीणां वस्त्रमहं स्पृशामि तदा दिलीपः मां दण्डयेत् किमेतद् भवति। तो वातः अपि अंशुकानि न असंशयत्। कासाम् अंशुकानि? तर्हि अस्ति वाणिनीनां। वाणिनी शब्दस्य अर्थः वर्तते नर्तकी, मत्ता नायिका। मत्ता, हाँ, तो मत्तानां। तो जब मत्तः भवति स किं करोति? अर्धमार्गे एव तत्र नर्तनं करोति अथवा तत्रैव स्वपीति। तत् एतादृश्यः वाणिन्यः आसन्, मत्ताङ्गनाः याः आसन्, निपीतसुराः निपीतमद्याः सत्याः याः मत्ताङ्गनाः, तो मद्येन मत्ताः भवेयुः अथवा यौवनेन मत्ताः भवेयुः। तो मत्ताङ्गनानां तो मदेन एव मत्ताः सन्ति इति प्रतीयते। कीदृशीनां वाणिनीनां? तो विहारार्धपथे गतानां। विहारस्य यः पथः अर्धं वर्तते तो अर्धमार्गे एव गतानां, पुनः तत्रैव तो वाणिनीनां विहारार्धपथे निद्रां गतानां। विहारार्धपथे निद्रां प्राप्तानां। यतो हि मदस्य अतिशयः वर्तते तो स्वकीयं संकेतस्थानं ताः न प्राप्तुम् अशक्नुवन्। मध्ये एव निद्रां प्राप्तवत्यः। तो विहारार्धपथे पथे निद्रां गतानां वाणिनीनां मत्ताङ्गनानां अंशुकानि वातोपि वायुरपि न असंशयत्। कदा? तो यस्मिन् महिंसा सति यस्मिन् दिलीपे एतां पृथिवीं शासति प्रशासति शति। यदा दिलीपः इमां पृथिवीं प्रशास्ति स्म तस्मिन् समये वातः अपि मत्ताङ्गनानां मर्धपथे सुप्तानां मत्ताङ्गनानां वसनम् अपि अंशुकानि अपि न अस्त्रंशयत्, न शिथिलीचकार, न पस्पर्श। तर्हि कस्य को लम्बयेत् आहरणाय हस्तं? तो तासां वाणिनीनाम् अंशुकानि आहर्तुं कः हस्तं लम्बयेत्? कि आशां शयानानां वाणिनीनाम् अहम् अंशुकानि गृह्णामि। तो वायो अपि भयं वर्तते, भयानक रसः वर्तते वातेपि। वातः ईदृशः वर्तते, ईदृशः
प्रशासकः दिलीपः आसीत्, मर्यादा ईदृशी आसीत् यत्र राज्ये स्त्रीणां रक्षा भवति। अतः त्वया तु वर्णीयः एव, मन्ये त्वया वृतः एव सम्यक् एव त्वं कृतवती यद् तत्र स्त्रीणां रक्षा भवति, स्त्रियः सुरक्षिताः सन्ति। अत्र दण्डापूपिका न्यायात् एवं अर्थापत्तिः अपि स्वीकर्तुं शक्यते कि मूषिकेन अपूपः भक्षितः, एतेन प्रतीयते दण्डः अपि भक्षितः भवेत्। तथैव अर्थापत्ति अलङ्कारः अत्र भवितुम् अर्हति। कश्चित् अपूपं बद्ध्वा, दण्डे अपूपं बद्ध्वा मित्रगृहे स्थापितवान्, अहम् आगच्छामि तदा मह्यं दण्डम् अपूपसहितं दण्डं देहि। किन्तु यदा आगतवान् तदा मित्रेण उच्यते, मित्र मूषिकेन दण्डः भक्षितः। तो मूषिकेन दण्डः एव भक्षितः, तर्हि अपूपस्य का वार्ता? अपूपं किमर्थं याचनीयम्? तर्हि दण्डापूपिका न्यायान् अन्यार्थावगम अर्थापत्तिः इति वर्तते। तो यस्मिन् महिंसा शतिवाणीनां निद्रां विहारार्थपथे गतानां भावो विना संशयदंशुमानि उल्लङ्घयेदाहरणाय हस्तम्। पुत्रो रघुस्तस्य पदं प्रशास्ति महाक्रतो विश्वजितः प्रयुक्ता चतुर्दिगावर्जितसंवृतान्यो युष्पात्रशेषामकरोत् विभूतिम्। तस्य एव दिलीपस्य पुत्रः अस्ति, स पुत्रः प्रशास्ति, पालयति। तत् स प्रशास्ति रघुः। कस्य तस्य त महा पुत्रो रघुस्तस्य पदं, दिलीपस्य पदं राज्यं प्रशास्ति महाक्रतो विश्वजितः प्रयोक्ता। महाक्रतुः महान् यागः वर्तते, विश्वजित नामकः यागः, विश्वजिता यजेत् इति श्रुतिवाक्यम् अपि वर्तते। विश्वजित नामकः यागविशेषः भवति। तो महांश्चासौ यः क्रतुः वर्तते, महायज्ञस्य विश्वजितः यागस्य अयं प्रयोगकर्ता अस्ति। किन्तु विश्वजिति यागे अनेन किं कृतं? तर्हि विभूतिं, यः स्वविभूतिं स्वकीयं ऐश्वर्यं मृतपात्र शेषाम् अकरोत्। मृतपात्रमेव शेषः अस्ति, यस्याः तादृशीं विभूतिम् अकरोत्, माने सर्वस्वं दत्तवान्, गृहे मृतपात्रमेव स्थापितवान् इति पूर्वमेव आगतं वर्तते। यदा कौत्सः आगतः याचनाय तदा समृण्मये वीतहिरण्मयत्वात् पात्रे निधायार्घ्यमरर्घ्यशीलः। एवं अस्ति। तदेव स्मारयति। तो विश्वजित यागकर्ता दिलीपस्य वर्तते पुत्रः रघुः, यः मृत्पात्रशेषां विभूतिं मृतपात्रशेषाम् अकरोत्। कीदृशीं विभूतिं? तच्चतुर्दिगा वर्जितसंवृताम्। तो चतस्रः यः दिशः सन्ति, तो चतस्रिभ्यः दिग्भ्यः अवर्जिताः, दिग्भ्यः आवर्जिताः माने आहृताः, एवं संहृताः सम्यक् वर्धिता या वर्तते विभूतिः, तां विभूतिं मने संपदं मृत्मात्रमेव शेषं कृतवान्। सर्वस्व दक्षिणाकः भवति विश्वजित यागः। विश्वजित यागः भवति सर्वस्व दक्षिणाकः। यत्किञ्चिदपि वर्तते तत् सर्वं देयमेव, न स्थापनीयं गृहे। तो एतादृशस्य विश्वजित यागस्य कर्ता तस्य दिलीपस्य पुत्रः रघुः आसीत्। पुनः आरूढमद्रीन् नुददीन् वितीर्य भुजङ्गमानां वसतिं
प्रविष्टम् ऊर्ध्वं गतं यस्य जनानुबन्धि यशः परिच्छेत्तुं यत्तयालम्। तो यस्य रघोः यशः इयत्तया परिच्छेतुं न अलम्। यस्य यशः इयत्तया परिच्छेतुं निश्चेतुं न शक्यते। अर्थात यस्य यशसः सीमा नास्ति। कियदस्ति रघोः यशं तो इयदस्ति रघोः यशम् इति एतावदेव अस्ति। इति परिच्छेतुं निश्चेतुं संकोचयितुं न शक्यते। अर्थात अनन्तं यस्य वर्तते यशः। कीदृशं यशः अस्ति तदेव वक्ति कि यत्तया तदेव परिच्छेतुं शक्यते यत् सीमितं भवति। यत् सीमितं भवति तस्य परिमाणं भवति। एतावत् परिमाणम् अस्ति। किन्तु रघोः यद् यशः वर्तते तत्तु असीमं वर्तते। सर्वत्र व्याप्तम् अस्ति। कुत्र कुत्र व्याप्तं त कथयति आरूढम् अद्रीन् पर्वतान् आरूढम् अस्ति यशः। पर्वतेषु तस्य यशः अस्ति। एवं उदधीन् अपि वितीर्णम् अर्थात समुद्रेषु अपि अवगाढं वर्तते तस्य यशः। तो उदधीन् वितीर्णम् पुनः भुजंगानां वसतिं प्रविष्टम्। तो भुजंगानां वसति वर्तते पातालम्। तो पातालं प्रविष्टम् पुनः ऊर्ध्वं गतम्। आकाशे सम्पूर्णं ब्रह्माण्डं व्याप्तम् ऊर्ध्वं गतम्। एवं च अनुबध्नाति इति अनुबंधी सर्वत्र जह संबध्यते यत् सर्वत्र संबध्यते यस्य संबंधः सर्वत्र अस्ति तत् अनुबंधी वर्तते। अर्थात अविच्छेदी अस्ति यस्य विच्छेदः कर्तुं न शक्यते। तो यस्य सर्वत्र संबंधः तस्य विच्छेदः कर्तुं न शक्यते। तो एतादृशं यस्य रघोः यशः अस्ति कीर्तिः सा यत्तया परिच्छेतुं निश्चेतुं न कीर्तिः शक्या। तो आरूढमुदधीन् आरूढमद्रीन् उदधीन् वितीर्णं भुजंगमाणां वसतिं प्रविष्टम् ऊर्ध्वं गतं यस्य अनुबन्धी यशः परिच्छेतुं यत्तयालम्। तो अनुबन्धी यशः परिच्छेतुं यत्तया अलम् नास्ति। इदानीम् अजे आगच्छति। असौ कुमारस्तमजोऽनुजातः त्रिविष्टपस्येव पतिं जयन्तः भूर्वीधुरं यो भुवनस्य पित्रा भूर्येण तम्यः सदृशं बिभर्ति। असौ कुमारः असौ यः कुमारः वर्तते यस्य सविधे त्वं स्थितासि स कुमारः अजः अस्ति और स अजः अस्ति तम अनुजातः। तस्य रघोः पश्चात् जातः। तो पुत्रः यः भवति स पश्चादेव भवति। तो तम अनुजातः अस्ति स अयं। कथं जातः तो त्रिविष्टपस्येव पतिं जयन्तः। त्रिविष्टपं स्वर्गः। तो स्वर्गस्य पतिः यः वर्तते इन्द्रः तम इन्द्रम् अनुजातः यथा वर्तते जयन्तः। इन्द्रस्य पुत्रः यथा जयन्तः अस्ति तथैव रघोः पुत्रः अयं वर्तते अजः वर्तते। जः कीदृशः अस्ति तो यः बिभर्ति धारयति। किं धारयति तो गुरुविं धुरं महतीं धुरं महान्तं भारं वहति। महतः राज्यस्य भारं वहति राज्य संचालनं करोति। कीदृशः स तद्दम्यः। तद्दम्य शब्दस्य अर्थः भवति दमन योग्यः यः भवति विनेयः यः भवति। तो दम्यः भवति तत्र
स ज शिक्षा ग्रहण काले उचितः वर्तते, यः शिक्षणीयः भवति स एव अस्ति दम्यः। यस्मै शिक्षा दीयते स भवति दम्यः, विनेयः भवति। तो यदा रघुः दम्यः आसीत्, शिक्षणीयावस्थायाम् आसीत्, तदानीमेव अर्थात् विद्यार्थी काले एव स महतीं धुरं महान्तं भारम् अयं बिभर्ति। तर्हि यः दम्यः रघुः भुवनस्य गुरुविं धुरं बिभर्ति। अजो दम्यः अजः अजः वर्तते। तो धुर्येण पित्रा शमन्, धुर्यः वर्तते जः माने धुरं जः भवति स भवति धुर्यः। और पिता वर्तते यत्र तस्य रघुः, तो पिता अस्ति यत्र रघु, तो धुर्येण पित्रा समं दम्यः स रघु स अजः गुरुविं धुरं, और गुरुवि अत्र लिखितं वर्तते किन्तु गुरुविं अस्ति तत्र। हाँ, गुरुविं धुरं विभर्ति, गुरुविं वर्तते अग्रे एवं। हाँ, धुर्येण पित्रा समम् अत्र एवं प्रतीयते। यथा द्वौ बलिवर्दौ भवता, तो एकः अल्पवयस्कः अस्ति, सोऽपि सकटे योजितः वर्तते, अपरः ततोपि युवा अथवा वृद्धः वर्तते। तो बालकः अल्पवयाः अपि यः वर्तते बलिवर्दः तथैव भारं कर्षति यथा बलिष्ठः स कर्षति। एवं भुवनं वर्तते राज्यम् अथवा भुवनराज्यम् अस्ति, शकटम् अस्ति भुवनरूपं। तद् भुवनरूपं शकटम् उभौ पित्रा सममेव वहति। पितुः ईषदपि स ऊनः नास्ति, पितुः समानः एव वर्तते। तो सदृशम् एव समानमेव स धुरं वहति। असौ कुमारस्तमजोऽनुजातः स्त्रीभिस्तपस्येव पतिं जयन्तः गुर्विं धुरं यो भुवनस्य पित्रा धुर्येण दम्यः सदृशं बिभर्ति। कुलेन कान्त्या वयसा नवेन आत्मनस्तुल्यममुं विश्वरत्नं समागच्छतु काञ्चनेन। तो सुनंदा अन्ते कथयति, अतः त्वम् अमुं वृणीष्व, त्वम् अस्याः वर्णं कुरु। त्वं वृणीष्व कीदृशम् अमुं, तो आत्मनः तुल्यं स्वतुल्यं तव योग्यः अयं वरः वर्तते। केन तो कुलेन, तो यथा तव कुलं पवित्रम् अस्यापि तो कुलेन, कान्त्यायपि शरीर शोभयायपि यादृशः अस्ति अजः, अजस्य यादृशी कान्ति अस्ति तादृशी एव कान्ति वर्तते इन्दुमत्या। तो कान्त्या एवं वयसा अपि वयः अपि वर्तते। अन्ये राजानः अपि आगताः, तत्र तेषां वयः केचित् अधिकं भवति, केचन वृद्धाः अपि भवितुम् अर्हन्ति, अनेकाः पत्न्यः सन्ति। तत्र तव वयः अस्य च वयः तुल्यं वर्तते। तो वयसा तुल्यम्। और वयः कीदृशं, तो नवेन वयसा, अस्यापि वयः वर्तते नवम। तो नवेन वयसा ये और विनय प्रधानैः तैः गुणैश्च, सर्वेषु गुणेषु
प्रधानं भवति विनयः एव। यदि विनयः नास्ति तर्हि सर्वे गुणाः दुर्गुणाः भवन्ति। एवं भवति। महाभारते एकदा अर्जुनेन आत्मवधः करणीयः आसीत्। तो स आत्मवधं कर्तुं यदा उद्यतः अर्जुनः तदा कृष्णेन विचारितम् अयं तु मदीयां योजनामेव परिवर्तयति आत्मवधं कृत्वा कि युधिष्ठिरस्य स निन्दां कृतवान्। तत्र बृहती कथा वर्तते। तो युधिष्ठिरस्य निन्दा कृता अनेन युधिष्ठिरः त्वम् इति शब्देन बहुधा तिरस्कृतः अर्जुनेन। तत्रैव एकः श्लोकः अस्ति कृष्णेन सह एव प्रेरितः आसीत् कि यदि युधिष्ठिरस्य वधं कर्तुं त्वमिच्छसि तदा त्वम् इति शब्देन सम्बोधय। त्वमित्यत्र भवन्तं वै ब्रूहि पार्थ युधिष्ठिरं त्वमित्युक्तो हि गुरुर्निहतो भवति भारत। तो निहतः भवति यदि गुरुं प्रति यदि एकः अपि अपमानः क्रियते तर्हि गुरुः निहितः भवति। तो गुरोः यदा अपमानः कृतः तदा अनेनैव विचारितम् अहमेव आत्मवधं करोमि, आत्महत्यां करोमि। एषा मदीया प्रतिज्ञा आसीत् यत् युधिष्ठिरस्य अपमानं यः करिष्यति तस्य वधं करिष्यामि। तदा आत्मवधं कर्तुम् उद्यतः तदा कृष्णेन सह शिक्षितः आत्मवधः भवति आत्मप्रशंसा। स्वगुणान् स्वयमेव त्वं वर्णय, विनयं त्यज। तो विनय त्यागेन सर्वे गुणाः दुर्गुणाः भवन्ति। सर कंटिन्यू करें। रेस्ट टू काम आएगा और भविष्य ठीक है। अस्तु तर्हि समापनीयः अपि एतत् समयं वर्तते। तर्हि धन्यवाद। तो विनयः प्रधानं येषु तैः गुणैः च तुल्यम् अमुं वृणीष्व। ते हे इन्दुमती त्वं कुलेन कान्त्या नवीन वयसा तै विनय प्रधानै गुणैश्च तुल्यम् आत्मनः तुलं तुल्यम् अनु वृणीष्व। अन्ते समर्थनं क्रियते रत्नं समागच्छतु काञ्चनेन। रत्नस्य योगः काञ्चनेन भवति। यदि रत्नस्य दुर्भाग्यं भवति तर्हि लौहे क्वचित् घटितं भवति। किन्तु त्वं रत्नम् असि। अयं काञ्चनः वर्तते स्वर्णः। तव रत्नस्य योगः काञ्चनेन भवति। तो रत्नं समागच्छतु काञ्चनेन इति सूक्तिः जाता। एवं कर्तुं शक्यते। एवम् अस्ति यथाशङ्ख्यं भवतु अथवा न भवतु किन्तु त्वम् इति कर्तृपदं वर्तते न कि त्वं वृणीष्व। और अग्रे वर्तते रत्नं समागच्छतु काञ्चनेन। त्वम् इति कर्तृपदं वर्तते रत्नमपि यत्र कर्तृपदं वर्तते। तो तेन प्रतीयते त्वं रत्नसदृशी और काञ्चनेन तो काञ्चनेन सदृशा अयम् अस्ति। अर्थान्तरन्यासस्तु अस्त्येव। इंदु अजस्य इंदुमत्याश्च यः उचितः सम्बन्धः अस्ति स विशेष सम्बन्धः अस्ति। और पुनः रत्नस्य काञ्चनेन सह सम्बन्धः नहीं। अत्र अर्थान्तरन्यासं न कुर्मः। अत्र दृष्टान्तालङ्कारः कर्तव्यः। यतो हि अर्थान्तरन्यासे एकं सामान्यं भवति एकः विशेषः। अत्र तु इंदुमती एवं च
अजः उभौ तु विशेषो पुनः रत्नमपि विशेषः रत्नमपि पदार्थविशेषः काञ्चनमपि पदार्थविशेषः तो उभयोः योगः अत्र वर्तते तो विशेषेण विशेषस्य समर्थनं यत्र भवति तत् दृष्टान्तः एव स्वीकरणीयः सामान्येन कदाचित् विशेषं तदा किन्तु पुनरन्येषां सर्वेषां प्रतिबिम्बं सामान्यं सामान्येन यदि भवति तदापि दृष्टान्तः एव विशेष विशेषेण तदापि दृष्टान्तः ततः सुनंदा वचनावसाने लज्जां तनूपेत्य नरेन्द्रकन्या दृष्ट्या प्रसादा मया कुमारं प्रत्यग्रहीत संवरणस्य देव। ततः सुनंदायाः वचनस्य अवसाने किं लज्जां तनुप्रीत्य तनुः मने कृषत्व तो लज्जा तो महती आसीत् और तनुः लज्जा आसीत् किंतु अतनुः लज्जा तनुप्रीत्य कम करके बहुत लज्जा थी वो बहुत लज्जा को कम करके तो च्वी प्रत्ययः वर्तते तभूत तद्भावे भवति तनुप्रीत्य सा नरेंद्र कन्या प्रत्यग्रहीत स्वीकृतवती कम स्वीकृतवती तम कुमारम स्वीकृतवती किम मालया नहीं अत्र दृष्ट्या दृष्ट्या स्वीकृतवती दृष्ट्या माने दृष्टवती कुमारम ततः सुनंदा वचनावसाने लज्जां तनुकृत्य सा नरेंद्र कन्या दृष्ट्या कुमारं प्रत्यग्रहीत दृष्ट्या एव दृशा एव प्रत्यग्रहीत कीदृशी दृष्टि आसीत् तो दृष्टि अपि बहुविधा भवति एवं भवति किन्तु प्रसादेन प्रसन्नतया अमलाया निर्मला दृष्टि भवति तो प्रसादेन अमलया दृष्ट्या कुमारं प्रत्यग्रहीत तो दृष्टेः उपमा दीयते संवरणस्रजा इव संवरणस्य सम्यक् रूपेण वर्णं यद् भवति तस्य स्रक् अस्ति न माला तो तन्माला सदृशी तस्याः दृष्टिः एव वर्तते तो माला सदृशी या वर्तते संवरणस्य या स्रक् वर्तते तत्सदृशी या वर्तते प्रसादेन हर्षेण निर्मला दृष्टि तया दृष्ट्या स्वीकृतवती एवं दृष्ट्वा एवं भवान् स्वीकृतः मया तो दृष्टि एव वदति दृष्टि एव सर्वं कथयति कि दृष्ट्या अहं मन्ये स्वीकृतः इति अजेनापि स्वीकृतं तो संवरणस्य स्रक् यथा भवति तो संवरणस्य स्रजा इव वरमालया इव प्रसादामलया दृष्ट्या कुमारं सा प्रत्यग्रहीत स्वीकृतवती अस्य अर्थः जातः सानुरागम् अपश्यत् प्रेम्णा सा पश्यत् सायूनि तस्मिन्नभिलाषबन्धं सशाकजालेन तया न वक्तुं रोमाञ्चलक्षेण सगायस्मिन् विद्वा निराक्रामतरालकृष्यः सा तस्मिन् यूनि अभिलाषबन्धं अनुराग प्रबंधम वक्तुं न शशाक कीदृशी तस्याः हिन्दुमत्याः तस्मिन् यूनि अजे अनुरागः वर्तते तम अनुरागं वक्तुं सा न शशाक न शक्तवती वचनेन न उक्तवती कि हाँ अयं
अयं मम अहम् अस्याम् अनुरक्तः अस्मि इति वचनेन सा न उक्तवती। कारणं तत्र किं वर्तते? शालीनता। शालीना शासि शालीनः भवति अधृष्टः, तो अधृष्टतया अधृष्टा एषा न अस्ति। यदि धृष्टा काचन भवति तदा स्वयं झटिति एव वदति मुखेन कि शब्देन यदा न उच्यते तावत् प्रेम प्रकटितं न भवति। यथा इदानीं क्वचित् भवति न आयु इत्यादि कुर्वन्ति तदेव तत्र मन्यते एवं, किन्तु तत्र चेष्टायाः अवसरः एव नास्ति। तो शालीना सा वर्तते, तो शालीनतया अधृष्टतया सा तस्मिन् यूनि यः वर्तते अभिलाषबन्धः तमभिलाषबन्धं वक्तुं सा न शशाक न शक्तवती किल। किन्तु रोमाञ्चलक्ष्ये न स गात्रयष्टिं भित्त्वा निराक्रामतराल ईष्या। किन्तु सहजः वर्तते अभिलाष प्रबन्धः प्रेम प्रबन्धः प्रेम यदस्ति तत् प्रेम निराक्रामत वही आगतवत, वह प्रेम बाहर निकल गया उसके शरीर को भेदन करके रोमांच के बहाने कि रोंगटे जो खड़े हो गए, रोंगटे खड़े हुए तो उससे लगा कि अंदर का जो प्रेम है वो बाहर आ गया। सब समझ गए, सुनंदा अपि ज्ञातवती सर की प्रेम वही आयातम। तो रोमांच लक्ष्येन, तो रोमांच व्याजेन, रोमांचः भवति रोमोद्गमः भवति, तस्य रोमांचस्य लक्ष्येन व्याजेन मल्लिनाथ लिखति व्याजः अपदेशः लक्ष्यं च। तो लक्ष्य शब्दः यत्र व्याजपरः वर्तते, व्याजस्य मिशस्य बोधकः। तो रोमांच व्याजेन तस्याः गात्रयष्टिं शरीर यष्टिं मने यष्ट्याकाराणि गात्राणि कृशानि गात्राणि भित्त्वा निराक्रमत। कस्याः? तो अराल केश्याः। तो अराल केश्याः, तो अरालाः सन्ति केशाः यस्याः तस्याः अराल केश्याः मने वक्रकुटिल केशायाः अराल केश्याः तस्याः। स अभिलाष बंधः रोमांच व्याजेन बहिः निस्थितवान्। तो बात है कि रोमांच हुआ, लेकिन कवि ने रोमांच का निषेध कर दिया लक्ष्य शब्द से कि रोमांच वो नहीं था, वो तो प्रेम निकला रोमांच का बहाना बना करके। तो अपहनुति अलंकार हुई, अपहनुति ही अस्ति, वस्तुतः रोमांचः अस्ति। स रोमांचः अनुरागजन्यः वर्तते, अभिलाष प्रबन्धजन्यः अस्ति, किन्तु तस्य निषेधः कृतः। तत्सायूनि तस्मिन् अभिलाषबन्धं शशाकशालीनतया न वक्तुं रोमाञ्चलक्ष्येन सगात्रयष्टिं भित्त्वा निराक्रामदरालकेश्या। तथागतायां परिहासपूर्वं सख्या सखीभिर्विलापभाषे तत्पश्चात उसके बाद सुनंदा ने कहा कि ठीक है, अब इनको आपने देख लिया, आप चले यहाँ से आगे दूसरे राजा की ओर। तो इंदुमती ने ईर्ष्या से ऐसे हाथ तान कर देखा दृश्य में। तो सुनंदा अपि परिहासं कर्तुं जानाति, सा तु ज्ञातवती एषा अत्र अनुरक्ता, किन्तु पूर्वं सा पीडितवती कि इतश्चल ततश्चल। तो इदानीमपि पृच्छति कि पुनः किम् अन्यत्र गन्तव्यम्। तर्हि उच्यते इंदुमत्यां तथागतायां सत्यां परिहास पूर्वं सख्या सुनंदया
सा सखी सुनन्दाया सखी जाता सखी का अस्ति तत्र वेत्रभृता प्रतिहार्या वेत्रम या विभर्ति तो वेत्रभृता सख्या परिहास पूर्वम आबभाषे उक्ता किम उक्ता तो हे आर्ये इंदुमती अन्यतः व्रजामः अन्यतः आवां व्रजामः चलामः अस्मदोद्वयोश्च इति वर्तते न तद्वा एकस्मिन्नपि तो वयं गीताः गच्छामः अन्यतः इति अथ एनां तदनन्तरं वधू या वर्तते सा वधू एनाम् इंदुमतीम् असूया कुटिलं ददर्श असूयया कुटिलं यथा भवति तथा ददर्श तो असूयया कुटिलम् असूया कुटिलम् इति क्रिया विशेषणं वर्तते दर्शन क्रियाया कि दर्शनम कीदृशम अस्ति इंदुमती का देखना कैसा है तो ईर्ष्या से टेढ़ा देखना है तो असूया कुटिलम ददर्श तो सख्याम इंदुमत्याम तथागतायाम ताम अवस्थाम प्राप्तायाम सत्याम परिहास पूर्वम वेत्रभृता सख्या सा सखी आबभाषे हे आर्ये अत्र अन्यत्र भजामः एवं वचने सति सा असूया कुटिलं तां ददर्श सा चूर्णगौरं रघुनन्दनस्य धात्रे कराभ्यां करभोगमूरु आसंजयामास यथा प्रदेशं कंठे गुणं मूर्धनिवाहुरागम् यही कल कहा था कि उसके सुनंदा के हाथ से पहना दिया माला सा इंदुमती आसंजयामास स्वयं न आसक्तवती स्वयं न परिधापितवती सा आसंजयामास किम आसंजयामास तर्हि अस्ति सा कीदृशी अस्ति तो करभोपमोरुः करभेन उपमा यस्य स करभोपमः और कर्भोपमो उरु यस्याशा सा करभोपमोरुः करभः यत्र वर्तते मणिबन्धात् कनिष्ठं करस्य करभो भवति अयं मणिबन्धः वर्तते इतः कनिष्ठापर्यन्तं यत् स्थानं गच्छति एतत् तत् जघटवज्जङ्घा उरुवत् प्रतीयते तो एनेन करभेन उष्ट्रेण उपमात्र न भवति करभ शब्दस्य अत्र उष्ट्रस्य चरणः तथा विधा न भवति तो मणिबन्धात् आकनिष्ठं करस्य करभो वहि तर्हि करभेन तस्याः पूर्वोः उपमा यत्र दत्ता अस्ति तो हे करभोपमोरुः माने करभोपमोरुः सा आसज्जया माश किम तो गुणम माने सृजम माल्यम मालां गुण शब्दस्य रज्जुवाचकः अत्र माल्यवाचक माल्यपरः तो गुणम कंठे आसज्जाया माश यथा प्रदेशम यथा स्थानम कीदृशं गुणम माने सृजम तो चूर्ण गौरम चूर्णेन मांगलिक चूर्णेन यत् गौरवर्णम आसीत् तस्यां मालायां मांगलिकः चूर्णः आसीत् सा तच्चूर्ण गौरम गुणम धात्री कराभ्यां धात्री या वर्तते सुनंदा तस्याः कराभ्यां कंठे रघुनंदनस्य कंठे यथा प्रदेशम आसज्जया माश अत्र उत्प्रेक्षा क्रियते यत् सा माला या वर्तते स ज गुणः वर्तते स मन्ये मूर्तः अनुरागः भवति अनुरागस्य तु शरीरं न भवति अमूर्तः पदार्थः भवति अत्र मन्ये कि मूर्तम् अनुरागम् इव गुणम् आसज्जयामास मूर्तः अनुरागः इव वर्तते स गुणः माल्यं तम धात्री कराभ्याम आसंजया माश न तो स्वयं आससंज इति मल्लिनाथेन लिख्यते कारणम अनौचित्यात् लिखति कि स्वयं शास्त्रक तस्य
अजस्य कंठे न न्यस्ता न स्थापिता। तो साचूर्ण गौरम रघुनंदनस्य राम गर्भो कमोरु आसज्जयामासयथा प्रदेशं कंठे गुणं मूर्तमिवानुरागम् तया सजा मंगलपुष्पमय्या विशालवक्षस्थललम्बया स नमस्तकण्ठातिलबाहुपाशा मिलनराजा वरजाम्बरेण्यः सवर्णीयः यः वर्तते अजः स अमंस्त मन धातु अस्ति अमंस्त अमंस्त लुंग लकार तो वरेण्यः स अमंस्त किम अमंस्त स अभिमतवान यत एषा दमयंती इंदुमती एषा इंदुमती माम आलिंगितवती कंठे आलिंगितवती वस्तुतः तु माल्यम अस्ति किंतु एषा स्रक पूर्वम अस्याः हस्ते अस्ति सा स्रक सुनंदायाः हस्ते गता और सुनंदा हस्तात् कंठे आगता तो तेन कल्पना कृता कि एवं हस्तं कृत्वा सा ताम आलिंगितवती तया अहम आलिंगितः तो आलिंगनम एव वर्तते अस्याः परंपरया भवतु अथवा साक्षात् भवतु तो एषा स्रक वस्तुतः एषा स्रक मया आलिंगिता स्रक यदा कंठे स्थापिता तदा अजेन कृतं भवेत् एवं तर्हि तेन विचिन्तितं यत् सा एव मया आलिंगिता तो वरेण्यः स तया स्रजा अमंस्त किम अमंस्त तो विदर्भ राजा वरजाम अमंस्त कि मानो इंदुमती ने ही अपना दोनों हाथ मेरे कंठ में डाल दिया है। तो कंठार्पित बाहुपाशाम कंठे अर्पितो और कंठे अर्पितः बाहवोः पाशः यया ताम विदर्भ राजा वरजाम अमंस्त अर्थात विदर्भ राजा वरजा जा वर्तते सा मयि कंठार्पित बाहुपाशायस्ति स्वबाहुपाशं मदीय कंठे एव कृतवती तो कया मन्यत तो तया सृजा कीदृश्या सृजा तो मंगल पुष्पमय्या मंगल पुष्पानि अधिकानि यत्र सन्ति या मंगल पुष्प रूपानि यानि सन्ति मयट प्रत्यय स्वरूपार्थे अथवा प्राचुर्यार्थे स्वीकरणीयः और पुनः विशालम यत् वर्तते वक्षस्थलं तत्र लंबया लंबमानया तो सह वरेण्या विशाल वक्षस्थल लंबया मंगल पुष्पमय्या तया सृजा विदर्भ राजा वरजाम कंठार्पित बाहुपाशाम अमन्यत कंठार्पित बाहुपाशत्वम एव विधेयं वर्तते कि इंदुमती या अस्ति सा मम आलिंगनं कृतवती मयि बाहुपाशं मम कंठे कृतवती इति एवं मतवान् अन्तिमस्तु नास्ति अस्तु शशिनमुपगतेयं कौमुदी मेघमुक्तं जलनिधिमरूपं तन्मुकन्यावतीर्णा इति संयोगा प्रीतयस्तत्रभोगा श्रवणकटुम्बानामेकवाक्यं विवदतु। इयं कौमुदी शशिनम उपगता एषा जा कौमुदी वर्तते एषा जा इंदुमती रूपा जो या कौमुदी सा शशिनम उपगता शशिनम अत्र शशि शब्देन कः ग्राह्यः अजः तो इयं कौमुदी
शशिनम उपगता कीदृशम शशिनम तो मेघ मुक्तम माने पूर्ण चंद्रम और निर्मलम चंद्रम मेघ मुक्तम इत्यनेन निर्मलम चंद्रम उपगता। पुनः जह्नु कन्याया वर्तते जाह्नवी गंगा सा अनुरूपम जलनिधिम अवतीर्णा। अनुरूपम मने रूपस्य योग्यम अनुरूपम तो अनुरूपम जलनिधिम अवतीर्णा। और इयं कौमुदी अनुरूपम मेघमुक्तम शशिनम उपगता इति पौरेषु पूर्वासिषु तत्र किम अभवत् कोलाहलः जाता सर्वे एवं कलकलं कृतवन्तः इति समय गुण योग प्रीतयः समयोः समगुणयोः योगः ये गुणाः इंदुमत्या यादृशा गुणाः तादृशा अजस्य तो समगुणौ अस्तौ एतौ तो समगुणयोः एतयोः यः योगः तेन प्रीतिः येषु जाता तादृशा पौराः ये सन्ति ते पौराः किं कृतवन्तः विबभ्रुः विबभ्रुः अस्ति न जी ये जो है हाँ तो इति पौराः नृपाणां श्रवणकटु ये नृपाः तत्र आगताः आसन् राजानः ये तत्र सन्ति तेषां श्रवणे कटु यत् एकं वाक्यं वर्तते तदेव वाक्यम् एकं विबभ्रुः माने विवृतवन्तः अर्थात उक्तवन्तः। सारे पौरजन जो हैं यही एक वाक्य बोलने लगे कि शशिनम उपगते यम कौमुदी। हाँ तो एतत् वाक्यम यदस्ति तत् नृपाणां कृते श्रवणकटु वर्तते वाक्यम वर्तते श्रवणकटु ये तत्र नृपाः सन्ति तो पौराणां वाक्यम श्रवणे कटु भवति येषां नृपाणां। हाँ हाँ असंगति अलंकार किं किं कर्तुम् अत्र शक्यते पीड़ा भवति असंगति हाँ एषा असंगति अलङ्कारस्तु भवति हाँ ध्वनिस्तु वर्तते येषां तत्र श्रवणकटुत्वम् असंगतिस्तु तथा असंगतिस्तु तथा न कर्तुं शक्यते मन्ये यतोहि सः माने श्रवणकटुत्वं यदस्ति तो श्रवणकटुरूपः ध्वनिः यः वर्तते स ध्वनिः नृपः श्रूयते तो नृपेषु एव दुःखम् अनुभूयते एष ध्वनिः तो कारणं तु एकस्मिन्नेव कारणम् एकस्मिन्नेव अधिकरणे अत्र कारणं जातम्। पुनश्च अमुम् इति शब्दः क्वचित् नास्ति अमुम् तु नास्ति इयम् अस्ति तो इयं कौमुदी इत्यत्र तु रूपकालङ्कारः अस्ति इयं कौमुदी और शशि पदेन तत्र अजः ग्राह्यः तो अत्र एक देश विवर्ती रूपकं स्वीकर्तुं शक्यते यतोहि शशिनी अजबोधकः शब्दः अत्र नास्ति शशि शब्दः एव उपमानवाचकः एव तत्र वर्तते एवं जलनिधि शब्दः अपि यः वर्तते तो इयं जह्नुकन्या एतत् वक्तुं शक्यते तो इयं जह्नुकन्या तो हाँ तो जलनिधि इत्यत्र अजस्य तो एक देश विवर्ती रूपकं श्रवण शब्दः
अन्धमत्या कृते अनर्थदायकः स च नृपाणां कृते दुःखदायकः अतः एव संगतिः श्रवणकटुत्वं वर्तते रूपमातु अस्ति उपरूपकं पौरैः उक्तं यदस्ति वाक्यं तो पौरैः उक्ते वाक्ये श्रवणकटुत्वं यदस्ति तत्तं नृपाणां हृदि श्रवणकटुः भवति और अन्येषां कृते तु आनन्ददायकः श्रवणं मधुरं भवति तो मधुरम् अपि वचनं कटुकायते पीड़ा होती सपत्नी बोले नृपा प्रतियोगितायां सर्वे आगता तो यः जितः तस्य प्रशंसा भवति तो प्रशंसा वचनं यत् अस्ति तो अहमपि प्रतियोगितायाम् आसं न तो मत्कृते कटु भवति अत्र विचारयितुं शक्यते प्रमुदितवरपक्षम् एकतस्तत् क्षितिपतिमण्डलमन्यतो वितानम् उषसि शररिव प्रफुल्लपद्मं कुमुदवनप्रतिपन्ननिद्रमासीत्। अत्र वर्तते प्रमुदिताः हर्षिताः सन्ति वरपक्षाः यस्मिन् वरपक्ष जिसमें प्रसन्न थे तो प्रमुदित वरपक्षम एकतः प्रमुदित वरपक्षम अन्यतः किम् अस्ति क्षितिमण्डलं क्षितिपमण्डलं क्षितिपानां राज्ञां मण्डलं किं वर्तते तो वितानं वर्तते भग्नाशम वर्तते तनाव में आ गया वितान मैंने विशेष तनाव में आ गया कि अब क्या करना है आगे युद्ध करेंगे वितानम शून्यम लिखति भग्ना सत्वात् अप्रहृष्टम आशा समाप्त हो गई इसलिए दुखी हो गए तर्हि कीदृशं तत्प्रतीयते तत्स्थानं तो उषसि शरैव उषः काले यथा शरः भवति तडागः भवति एकतः किं भवति प्रफुल्लपद्मं प्रफुल्लानि पद्मानि यस्मिन् तत् भवति और कुमुदवन प्रतिपन्न निद्रम कुमुदवनैः प्रतिपन्ना स्वीकृता निद्रा यस्मिन् तत् तो उषः काले सरसः यथा स्थिति भवति सरसः स्थिति वर्तते कि सरसि एकस्मिन् क्षेत्रे पद्मानि विकसितानि सन्ति एकस्मिन् क्षेत्रे कुमुदं मुद्रितं तथैव एतत् अत्र एतत् स्थानं यत् वर्तते तस्मिन् स्थाने एकतः वरपक्षं प्रमुदितं वर्तते एकतः गुरुचरणेभ्यः भूयान्सि धन्यवाद वचनानि समर्प्यन्ते। अद्य गुरुवः स्वस्थानं गमिष्यन्ति। कार्यशालातः